ष्णुहृदयस्तोत्रस्य सङ्कर्षण ऋषिः अनुष्टुप्तृष्टुप् च यथा योगं चन्दः श्रीमहाविष्णुपरमात्मा देवता भगवत्प्रीत्यर्थे जपि विनियोगः ममाग्रतः सदा विष्णुः पृष्टतस्यापि केशवः गोविन्दो दक्षिणे पार्श्वे वामे च मधुसूदनः उपरिष्ठात्तु वैकुण्ठो वराह पृथिवीतले अवान्तरद्दिशु यास्तु तासु सर्वासु माधवः गच्छतस्तिष्ठतो वापि जाग्रतस्वपतोऽपि वा वासुदेवमयोव्याहं। वासुदेवमयो व्याहम् अव्यक्तं चैवास्यं योनौ वदन्ति व्यक्तं त्येहं दीर्घमायुर्गदिं वह्निं वक्त्रं चन्द्रपूर्व्यो च नेत्रे दिश श्रोते प्राण महुस्त्यवायुं वाचा वेदाहृदयं वैनभश्च पृथिवीपादौ तारकारो मकूपा साङ्गूपाङ्गह्यधिदेवता च विद्या ह्युपस्थं समुद्रा तं देवदेवं शरणं प्रजाना यज्ञात्मकं सर्वलोकप्रतिष्ठितं यज्ञं वरेण्यं वरदं वरिष्ठं ब्रह्माणमीशं पुरुषं नमस्ते आद्यं पुरुषमीशानां पुरहूतं पुरुष्टुतं ऋतमेकाक्षरं ब्रह्मव्यक्ताव्यक्तं सनातनम् महाभारतकाख्यानं कुरुक्षेत्रं सरस्वतीं केशवं गङ्गां च कीर्तयन्नावसीदति भूः पुरुषाय पुरुषरूपाय वासुदेवाय नमो नमः ॐ भुवं पुरुषाय पुरुषरूपाय वासुदेवाय नमो नमः ॐ सुवः पुरुषाय पुरुषरूपाय वासुदेवाय नमो नमः ॐ भू भुव सुः पुरुषाय पुरुषरूपाय वासुदेवाय नमो नमः ॐ प्रद्युम्नाय पुरुषाय वासुदेवाय नमो नमः ॐ अनिरुद्धाय पुरुषाय वासुदेवाय नमो नमः ॐ भवोद्भवाय पुरुषाय वासुदेवाय नमो शवाय पुरुषाय वासुदेवाय नमो नमः ॐ नारायणाय पुरुषाय वासुदेवाय वासुदेवाय नमो नमः ॐ विष्णवे पुरुषाय वासुदेवाय नमो नमः ॐ मधुसूदनाय पुरुषाय वासुदेवाय वासुदेवाय नमो नमः ॐ वामनाय पुरुषाय वासुदेवाय नमो नमः ॐ वामनाय पुरुषाय वासुदेवा ओ नमः ॐ ऋषिकेशाय पुरुषाय वासुदेवाय य वासुदेवाय नमो नमः ॐ सत्याय पुरुषाय वासुदेवाय नमो नमः ॐ ॐशनाय पुरुषाय वासुदेवाय पुरुषाय वासुदेवाय नमो नमः ॐ सत्पुरुषाय पुरुषाय वासुदेवाय नमो नमः ॐ विष्णुशतः सहस्रनेत्र पुरुषाय वासुदेवाय नमो नमः य इदं विष्णुहृदयमधीयते ब्रह्ममात्याय पूतो भवति पतित पतितसम्भाषणा पूतो भवति सुरापाना पूतो भवति सुवर्णस्तेय पूतो भवति असत्यभाषणात् भवति अगम्यागमनात् भवति वृषवीगमनात् पूतो भवति अनेकक्रतुसहस्रेणेष्टं भवति गायत्र्या षष्ठि सहस्राणि भवति अष्टौ ब्राह्मणान् ग्राहयित्वा विष्णुलोकमाप्नोति मानसेन गतिर्भवति न मन्त्रः यत्र यत्रे च तत्र तत्रोपजायते स्मरति चात्मानं भगवान् महाविष्णुरीत्या अस्य स्तोत्रस्य सङ्कर्षण ऋषिः अनुष्टुप् च यधा योगं छन्दः श्रीमहाविष्णुपरमात्मा देवता भगवत्प्रीत्यर्थे जपे विनियोगः सङ्कर्षण ममाग्रतः सदा विष्णुः पृष्टतस्यापि केशवः गोविन्दो दक्षिणे पार्श्वे वामे च मधुसूदनः उपरिष्ठा वैकुण्ठो वराह पृथिवीतले अवान्तरद्दिशु यास्तु तासु सर्वासु माधवः गच्छतस्तिष्ठतो वापि जाग्रतस्वपतोऽपि वा नरसिंहकृतागुप्ती वासुदेवमयो अव्यक्तं चैवास्यं योनौ वदन्ति व्यक्तं त्येहं दीर्घमायुर्गतिं च वह्निं वक्त्रं चन्द्रपूर्व्यो च नेत्रे दिश श्रोते प्राणमहुश्च वाचा हृदयं वैनभश्च पृथिवीपादौ तारकारो मकूपा साङ्गूपाङ्गह्यधिदेवता च विद्या ते सर्वेता समुद्रा देवदेवं, शरणं प्रजाना यज्ञात्मकं सर्वलोकप्रतिष्ठितं यज्ञं वरेण्यं वरदं वरिष्ठं ब्रह्माणमीशं पुरुषं नमस्ते आद्यं पुरुषमीशानां पुरहूतं पुरुष्टुतं ऋतमेकाक्षरं व्यक्तं सनातनं महाभारतकाख्यानं कुरुक्षेत्रं सरस्वतीं केशवं गाञ्च गङ्गां च कीर्तयन्नावसीदती पुरुषरूपाय वासुदेवाय नमो नमः ॐ भुवं पुरुषाय पुरुषरूपाय वासुदेवाय नमो नमः ॐ सुवः पुरुषाय पुरुषरूपाय वासुदेवाय नमो नमः ॐ भू भुव पुरुषाय पुरुषरूपाय वासुदेवाय नमो नमः ॐ प्रद्युम्नाय पुरुषाय वासुदेवाय नमो नमः ॐ अनिरुद्धाय पुरुषाय वासुदेवाय नमो नमः ॐ भवोद्भवाय पुरुषाय वासुदेवाय नमो नमः ॐ केशवाय पुरुषाय वासुदेवाय नमो नमः ॐ नारायणाय पुरुषाय वासुदेवाय मधुसूदनाय पुरुषाय वासुदेवाय नमो नमः ॐ त्रिविक्रमाय पुरुषाय वासुदे वासुदेवाय नमो नमः ॐ वामनाय पुरुषाय वासुदे य पुरुषाय वासुदेवाय नमो नमः वासुदेवाय नमो नमः ॐ सत्याय पुरुषाय वासुदेवाय नमो नमः ॐ ॐशनाय पुरुषाय वासुदे य वासुदेवाय नमो नमः ॐ सत्पुरुषाय पुरुषाय वासुदेवाय नमो नमः प्रणवेन्द्र विष्णोशत सहस्रनेत्र पुरुषाय वासुदेवाय नमो नमः य इदं विष्णुहृदयमधीयते ब्रह्मवात्याय पूतो भवति पतित पतितसम्भाषणा पूतो भवति सुरापाना पूतो भवति य पूतो भवति असत्यभाषणात्पतो भवति अगम्यागमनात् पतो भवति वृषवीगमनात् पूतो भवति अनेकक्रतुसहस्रेणेष्टं भवति गायत्र्या षष्ठि सहस्राणि जप्ता भवति ्राह्मणान् ग्राहयित्वा विष्णुलोकमाप्नोति मानसेन गतिर्भवति न मन्त्रः यत्र यत्रे च तत्र तत्रोपजायते स्मरति चात्मानं भगवान् महाविष्णुरीत्या